मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायोन् देवानमन्त्यं सरसं गणः नरा नमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महाद्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवमेकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशक्तिधरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायोन् देवानमन्त्यं सरसं गणः नरा नमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महाद्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवमेकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशक्तिधरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायोन् देवानमन्त्यं सरसं गणः नरा नमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महाद्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवमेकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशक्तिधरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायोन् देवानमन्त्यं सरसं गणः नरा नमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महाद्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं
वसुकिं गन्धं भूषणं वाणीशङ्क्तिन्दरं देवं वाकराय नमो नमः यत्र यन्द्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायं देवानमन्त्यं सरसं गणः नरानमन्ति देवेशं नाकराय नमो नमः महादेवं महात्मनं महाढ्यं परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवमेकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशङ्क्तिन्दरं देवं वाकराय नमो नमः यत्र यन्द्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायं देवानमन्त्यं सरसं गणः नरानमन्ति देवेशं नाकराय नमो नमः महादेवं महात्मनं महाढ्यं परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवमेकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशङ्क्तिन्दरं देवं वाकराय नमो नमः यत्र यन्द्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायं देवानमन्त्यं सरसं गणः नरानमन्ति देवेशं नाकराय नमो नमः महादेवं महात्मनं महाढ्यं परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवमेकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशङ्क्तिन्दरं देवं वाकराय नमो नमः यत्र यन्द्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम्
नित्यान्ध्ययन्ति योगिनः कामदं मोक्षदं चैवम् ओङ्काराय नमो नमः नमन्तीर्षायों देवानमन्त्यं सरासङ्गनः नरानमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महान्ध्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवम् एकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशक्तिधरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओङ्कारं बिन्दुसंयुक्तं नित्यान्ध्ययन्ति योगिनः कामदं मोक्षदं चैवम् ओङ्काराय नमो नमः नमन्तीर्षायों देवानमन्त्यं सरासङ्गनः नरानमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महान्ध्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवम् एकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशक्तिधरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओङ्कारं बिन्दुसंयुक्तं नित्यान्ध्ययन्ति योगिनः कामदं मोक्षदं चैवम् ओङ्काराय नमो नमः नमन्तीर्षायों देवानमन्त्यं सरासङ्गनः नरानमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महान्ध्यां परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवम् एकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसुकिं गन्धं भूषणं वाणीशक्तिधरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओङ्कारं बिन्दुसंयुक्तं नित्यान्ध्ययन्ति योगिनः कामदं मोक्षदं चैवम् ओङ्काराय नमो नमः नमन्तीर्षायों देवानमन्त्यं सरासङ्गनः नरानमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महान्ध्यां परायणं महापापहरं देवं माकराय नमो नमः
श्रीकराय नमो नमः वाहनं शम्भो यस्य वसो गिहिं गन्धं भूषणं वाणीशङ्क्तिन्दरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवम् ओंकाराय नमो नमः नमन्तीर्षायो देवानमन्त्यं सरसं गणः नरानमन्ति दिवेशं नाकराय नमो नमः महादेवं महात्मनं महाढ्यं परायणं महापापहरं देवं माकराय नमो नमः शिवं शान्तं जगन्नाथं लोकनुग्रहकारकं शिवम् एकं पदं नित्यं श्रीकराय नमो नमः वाहनं शम्भो यस्य वसो गिहिं गन्धं भूषणं वाणीशङ्क्तिन्दरं देवं वाकराय नमो नमः यत्र यन्त्रस्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां याकराय नमो नमः इति श्रीशिवं षडक्षरस्तोत्रं सम्पूर्णम्